नमस्ते। सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। चेन्नई राज्ये करूर् देशे सम्पद्यमान सम्मेलने मृदानां 140 जनानां कृते TVK अध्यक्षः चलच्चित्रतारं च विजय महोदयः अनास्था प्रकटितवान् इति चेन्नई उच्चन्यायालयः निर्णयं कृतवान् अस्ति। यः कोऽपि जनः नेता वा नियमस्य पुरतः अधीताः न भवन्ति इति न्यायालयः अभिप्रैति स्म। बालकाः मृताः अपि विजय तद्देशं निलीय गतवान् इति व्यवहारशाला निरीक्षितवान्। यथार्थनेतुः प्रतिबद्धता ईदृशी न भवेत्। विजय महोदयं विरुद्ध्य व्यवहारार्थं पुरतः गन्तुं सर्वकारः किमर्थं विलम्बं करोति इति न्यायालयः अपृच्छत्। दुरन्तम् अन्वेष्टुं विशेष अन्वेषणसङ्घं नियुज्य तमिळ्नाडु सर्वकारः अतीतवर्षे ओलिम्पिक्स् मातृकायां परीक्षणं कृत्वा विजयीभूतायाः केरळराज्यविद्यालय कायिकप्रतिभायाः द्वितीयवर्ष आरम्भः अक्टोबर् मासस्य 21 दिनादारभ्य 28 दिनं 7 दिनं यावत् अनन्तपुर्यां प्रचालयितुं सर्वकारः निश्चिताय। राजधानीनगर्याः 12 वेदिकासु एव भिन्नशेषिविभागछात्रान् अन्तर्भाव्य मत्सराणि आरभन्ते। विद्याभ्यासमन्त्री रक्षाधिकारी सार्वजनीनभक्ष्यवितरणमन्त्री श्री AR अनिल अध्यक्षश्च भवतः। अनन्तपुरी चन्द्रशेखरन् नायर क्रीडाङ्गणं, जिम्मी जॉर्ज स्टेडियम प्रभृतिषु 12 वेदिकायामेव मत्सराणि वर्तिष्यन्ति। 20,000 मत्सरार्थिनः भागभाजः भवेयुः। धन्यवादः।